दशकं 4 अष्टाङ्गयोग तत्सिद्धिप्रकारश्च कल्यत मम कुरुष्व तावतीं कल्यते भवतुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममि सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारये दिशणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरस्वरूपमन्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायका आश्रिता पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुख कल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनः मंशुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमहरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेदसपदमतः पुरैव वा तत्र वा तव पदे तवावसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु परा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षुतिपयो महो निलद्यो महत्प्रकृति सप्तकावृत्तिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि मां गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण किल गुरो भगवन् नमस्ते।